नमस्कारः वाग्देव्यै नमः। अस्मिन् चलच्चित्रे अहं कस्यचन उच्चारणदोषस्य विषये विवक्षामि। केचन शब्दाः भवन्ति संस्कृतभाषायां हलन्तशब्दाः, तेषाम् अन्ते हल् अक्षरं भवति, नाम व्यञ्जनमेव भवति, स्वरो न भवति, नाम अच् अक्षरं न भवति। राम इत्यत्र अन्ते अकारः श्रूयते। मरुत् इति शब्दस्य अन्ते तावत् स्वरो न श्रूयते, तकारः व्यञ्जनं श्रूयते। अतः मरुत् इति हलन्तशब्दः। एवमेव अगच्छन् अवदन् इत्येतयोः अन्ते नकारः श्रूयते, तेन तौ हलन्तशब्दौ। केचन तज्जनाः हलन्तशब्दानाम् उच्चारणे अन्ते ह्रस्वं संवृतम् अकारं योजयन्ति, यथा ते अगच्छन् इति वदन्ति। अगच्छन् इति वचनेन द्वेधा दोषौ द्वौ दोषौ ज्ञायते। आदौ अगच्छन् इति वचनेन नकारद्वयं श्रूयते, वर्तते तु एक एव नकारः। अगच्छन् इत्यत्र एकः एव नकारः, अगच्छन् इत्यत्र कदाचित् नकारद्वयं यथा स्यात् तथा श्रूयते। अवदन् इति तत्रापि, अपि च मूले अविद्यमानस्य संवृतस्य सुष्ठुच्चारितप्रायस्य संवृतस्याकारस्यापि श्रुतिस्तत्र भवति। ननु अवदन् इत्यत्र इति श्रूयते, स खलु ह्रस्वः संवृतः सुष्ठुच्चारितप्रायः अकारः, तथा न स्यात्। ते अगच्छन्, ते अवदन्, ते गायन् इत्यनेन आलम्। रामाः अगच्छन्, राघवाः अगच्छन्, हरयो गच्छन् इत्यनेन आलम्। अगच्छन् इति मा भूत्। एवं केचन वदन्ति तत्र अन्ते स्वरं विना व्यञ्जनस्य स्पष्टं श्रावणं वा न भवति, न सम्भवति एव इति। तेनैव कारणेन वयं तत्र युञ्ज्महे ह्रस्वाकारं कञ्चन इति तेषां वादः। तथा चेन्न, तन्नोचितम्। अवदन् इत्यत्र स्पष्टं तत्र नकारः श्रूयते, अवदत् इत्यत्रापि स्पष्ट अन्ते तकारः श्रूयते। तद् इत्यत्र प्रायेण तत्र दकारोऽस्ति वा तकारोऽस्ति वा इति भ्रमः कदाचित् सम्भवेत्, परन्तु चिन्ता नास्ति। द्वेधापि श्रुते व्याकरणदोषो न समुद्भवति। अतः यथोक्तं पूर्वम् अवदन् अगच्छत् इति संवृताकारोच्चारणेन विना अन्ते साधुच्चारणचिकीर्षुः कुर्यात् उच्चारणम्। अनेन प्रोत्साहनेन स्वाभिप्रायाभिव्यञ्जनेन चलच्चित्रमिदं समापयामि।